नारायणाद् ब्रह्मा जायते, नारायणाद् रुद्रो जायते, नारायणादिन्द्रो जायते, नारायणात् प्रजापतयः प्रजायन्ते, नारायणाद् द्वादशादित्या रुद्रा वसवः सर्वाणि च छन्दागुंसि, नारायणादेव समुत्पद्यन्ते, नारायणे प्रवर्तन्ते, नारायणे प्रलीयन्ते। ॐ अध नित्यो नारायणः, ब्रह्मा नारायणः, शिवश्च नारायणः, शक्रश्च नारायणः, द्यावापृथिव्यौ च नारायणः, कालश्च नारायणः, दिशश्च नारायणः, ऊर्ध्वश्च नारायणः, अधश्च नारायणः, अन्तर्बहिश्च नारायणः, नारायण एवेदगुं सर्वं यद्भूतं यच्च भव्यं, निष्कलो निरञ्जनो निर्विकल्पो निराख्यातः, शुद्धो देव एको नारायणः, न द्वितीयोऽस्ति कश्चित्, य एवं वेद स विष्णुरेव भवति, स विष्णुरेव भवति।